विचक्रमे त्रयधानुदेवतां समूढमस्य भागं गर्हे विष्णुर्विष्णुर्विष्णुर्विष्णुर्विष्णुः तदङ्गा कलशाराधनं करिष्ये कलशे गन्धपुष्पाक्षतैरभ्यर्च्य कलशे गन्धा पुष्पाक्षतैरभ्यर्च्य कलशस्योपरि हस्तन्निधाय ओं कलशस्य मुखे विष्णुः कंठे रुद्रसमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगुणा स्मृतः कुक्षोदसागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽधयजुर्वेद सामवेदाक्षधर्मणः अङ्गे तु दहिता सर्वे कलशाम्बुसमाश्रिताः ओम आकलशेषु धावते पवित्रे परिशिच्यते क्षैर्यज्ञेषु वर्धते आपो वायुर्भं विश्वा भूतान्याव प्राणावापः अशवापो नमापो मृतमाप स्मराणापो विराणाप स्मराणाप छन्दागुष्यापो ज्योतिगुष्यापो युजागुष्याप सत्यवाप सर्वा देवता आपो भूर्भुवस्वरापवं गंगे चमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् नरसिंहकुरु कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी विख्याता पंचगंगा प्रकीर्तिताः आयान्तु देव पूजार्नुक्षेकारकः सर्वतीर्थानावाक्य कलशोदकेन शंखं प्रक्षाल्य ओं भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः श्रीरङ्गैः दुष्टुवागुंसस्तनोभिः यजेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षोरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओं शांति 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 कलशोदकेन शंखं प्रक्षाल्य क्षालितशंखमाधारे निक्षिप्य शंखे जलमापूर्य गन्धपुष्पाक्षतैरभ्यर्च्य शंखमूले ब्रह्माणमावाहयामि शंखमध्ये महाविष्णुमावाहयामि शंखहृदये आदित्यमावाहयामि शंखाग्रे गंगा सरस्वतीमावाहयामि शंखादौ चंद्रदेवत्वं कुक्षौवर्णदेवतं वृक्षे प्रजापतिस्तत्रग्रे गंगा सरस्वती कंपुरासागरोत्पन्ना विष्णाविकरे पूजित सर्वदेवेभ्यः पांचजन्य नमोस्तुते पांचजन्यादि विद्महे पापमानाय धीमहि तन्न शंख प्रचोदयात् शंखोदकेन अभिषेकमण्डपादि अभिषेकोपकरणानि देवमात्मानं सम्प्रोक्ष्य कलशे किञ्चिन्निनीय पुनः शंखं पूरयित्वा आधारे शंखं संस्थाप्य शंखमुद्रां चक्रमुद्रां धेनुमुद्रां प्रदर्श्य ओं नमः शिवाय पीठार्चनं करिष्ये पीठमध्ये आधारशक्तिये नमः ओं कूर्माय नमः ओं महावराहाय नमः ओं नन्दाय नमः दिग्गजेभ्यो नमः प्राग्द्वारे द्वारचे नमः धात्रे नमः दक्षिणद्वारे द्वारचे नमः चण्डाय नमः वचण्डाय नमः पश्चिमद्वारे द्वारचे नमः जयाय नमः विजयाय नमः उत्तरद्वारे द्वारचे नमः बलाय नमः प्रभयाय नमः मध्ये चिच्छक्ते नमः माजाशक्ते नमः क्रियाशक्ते नमः दुर्गाय नमः गंगणपते नमः क्षेत्रपालकाय नमः तन्मध्ये श्वेतद्वीपाय नमः श्वेतमध्ये कल्पवृक्षाय नमः कल्पवृक्षस्याद आसनाय नमः आसनमध्ये धांगधपरिवार श्री भवानीन्द्रस्वामिने नमः ध्यानं शान्तं पद्मासनस्थं शशिधरमकुटं पंचवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयोदवहंसाङ्कुशं वामभागे नानालङ्कारयुक्तस्फटिकमणिनिभं पार्वतीशं नमामि वागर्धाविवसंपृक्तौ वागर्धप्रतिपत्तये जगदपितरौ वन्दे पार्वती परमेश्वरौ श्रीभवानीन्द्रस्वामिने नमः ध्यायामि ध्यानं समर्पयामि सद्यो जातं प्रपद्यामित्यावाहयामि सद्यो जाताय वै नमो नमः आसनं समर्पयामि भवे भवेन पादयोः पाद्यं समर्पयामि अतिभवे भवत्वा मस्तयोः अर्घ्यं समर्पयामि भवोद्भवाय नमः तमनीं समर्पयामि वामदेवाय नमः स्नानम् ओं अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप् छन्दः अघोर ऋषिः संकर्षणमूर्तिस्वरूपो ज्योतावादित्यः परमपुरुषः स एष रुद्रो देवता अग्निकृजनमाजामिष्टगाजागुम् एकरुद्रीये जपाभिषेचने विनियोगः सकलस्य श्रीरुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः रुद्रानुष्टुभः तिस्रः पङ्क्तयः सप्तानुष्टुभाद्वे जगत्यौ परमेश्वर ऋषिः सांब सदाशिव अनुग्रह प्रसाद सिद्ध्यर्थे भक्ति ज्ञानपूर्वक धर्मकार्याचरण योग्यता सिद्ध्यर्थे समस्तभावक्षयार्थे सर्वप्रायश्चित्तार्थे व्याधिमोचनार्थे जीवितार्थे मोक्षार्थे भवानीन्द्रस्वानुग्रह प्रसादार्थे जपाभिषेचने विनियोगः ओं नमः शम्भवे च अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः ओं मया भवे च दर्शपूर्णमासात्मने तजनीभ्यां नमः ओं नमः शंकराय च चातुर्मास्यात्मने मध्यमाभ्यां नमः ओं मयस्कराय च निरूढ़ शुबंधात्मे अनामिकाभ्यां नमः
ओम नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः ओम शिवतराय च सर्वकर्तात्मने कृतलकरपृष्ठाभ्यां नमः ओम नमः शंभवे च अग्निहोत्रात्मने हृदयाय नमः ओम मया भवे च दर्शपूर्णमासात्मने सरसे स्वाहा ओम नमः शंकराय च चातुर्मास्यात्मने शिखायै वसतु ओम मयस्कराय च निरूढवशबन्धात्मने कवचाय हुम् ओम नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वोषडु ओम शिवतराय च सर्वकर्तात्मने अस्त्राय वटु भूर्भुवस्फुरामिग्बन्धः ध्यानम् आपातालनभस्थलान्त भुवन ब्रह्माण्डमाविस्फुरतु ज्योतिस्फाटिकलिङ्गमूलिवलसत् पूर्णेन्दुभान्तां भवैः अस्तोकाप्रतलोकमीशमनिशम् रुद्रानुवाकाञ्जपन् ध्यायेन्नीप्सति सिद्धये धृतिपदम् विप्रोऽभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेह भसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः कलितशशिगलाश्चण्डकोदण्डहस्ताः यक्षा रुद्राक्षभूषाः प्रणतभयहरः शाम्भवामूर्तिभेदाः रुद्राः श्रीरुद्रसूक्त प्रकटितविभवानः प्रयच्छन्तु सौख्यम् ओम शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मे अर्धञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामजश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवबुधोद इषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामदते नमः यात इषु शिवतमः शिवं बभूवते धनुः शिवाचरव्याजातवतया नो रुद्रमणय याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासिन्तमया गृह्यन्ताभिजागशीः यामिषं गृह्यन्तहस्ते बिभर्षस्तवे शिवां गिरित्रतां गुरुमायुधं ये पुरुषं जगदु शिवेन वजधात्वा गिरिसाच्छा वदामसि यथा न सर्वमिज्जगदयक्ष्मगुं सुमना असतु अभ्यवोचदधिवक्ता प्रथमो देव्याभिषगु अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणपदमभ्रः सुमङ्गलः ये चेमागं रुद्राभितो दिक्षुषिता सहस्रशो वैशाखं हेडजीमहे ओम नमः शिवाय असव्यावसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नदहार्यः उतैनं विश्वाभूतानि च दृष्टो मठयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुजे अथो जयसत्पानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्मनः स्मोभयोरार्तियोर्जां याश्च देहस्तैषवः पराता भगवो भव अपतत्य धनुस्त्वगं सहस्राक्षसदे शुधे निहिरहिल्यानां मुखाशिवो न सुमना भव विजह्नः कपर्दिनो विशल्यो बाणभागं मुदा अनेशन्नस्येषवाभुरस्त्रिशङ्गतिः यातेः धर्मेढष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्वमेक्ष्मया परिभुजा नमस्ते अस्माजुधाजानातताय धृष्णवे भाभ्यामदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अधो य इषुधिस्तवारे अस्मन्निषेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्येदिशाञ्जपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराजद्विषीमते पदीनां पतये नमो नमः बभ्रुषाय निव्याधिनेन्नानां पतये नमो नमः हरिकेशायोपवीतिने पुष्टानां पतये नमो नमः भवस्य हेत्यै जगतां पतये नमो नमः रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूतायाहंत्य यवनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमः मन्त्रणे वाणिजाय कक्षाणां पतये नमो नमः भुवन्तये वारिवस्कृतायूषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वानां पतये नमः नमः सहमानाय व्याधिना व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थाजूनां पतये नमो नमो निचेरवे परिजराजारण्यानां पतये नमो नमः सृकाविभ्यो जिघागुं दुभ्यो उष्णतां पतये नमो नमो सिमभ्यो नक्तं जरद्भ्यः प्रकृन्तानां पतये नमो नमः पुष्टीषिणे गिरिजराजकुलुञ्चानां पतये नमः इषुमद्भ्यो धन्वाभिभ्यश्च वो नमो नमः आतन्वानेभ्यः
प्रतिदधानेभ्यश्च वो नमो नमः आजच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमः सिद्ध्यो विद्यद्भ्यश्च वो नमो नमः आशीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रुगुम्हतीभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहेतृभ्यश्च वो नमो नमः सक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः यशगुरुभ्यो धन्वगुरुभ्यश्च वो नमो नमः मृगयुभ्यः कानिभ्यश्च वो नमो नमस्ताभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विविष्टाय च नमो मेढष्टमाय च सुमते च नमो हरस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवेजाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्मिजाय च वस्वन्याय च नमः श्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः शोभ्याय च प्रतिधर्याय च नमो याम्याय च क्षेम्याय च नमो वर्वर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रभाय च प्रतिश्रभाय च नमः आशुषेणाय च सुरधाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने शेषुधिमते च नमस्तीग्ने च भेदाय धने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च धरस्याय च नमो नाभ्याय च वैषन्ताय च नमः कूप्याय च पट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईदृशाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुभाय च हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च ऋणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्ध्याय च कूल्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्प्याय च भेन्याय च नमः सिगत्याय च प्रभाक्याय च नमः हिरण्याय च प्रबध्याय च नमः चिगुंसिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्फ्याय च येह्याय च नमः काट्याय च वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः भूर्मिजाय च सोर्म्याय च नमः पर्ण्याय च वर्णशत्याय च नमो पघुरमाणाय च विघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो भक्षिरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पदे दरिद्रं नीरलोहित येषां पुरुषाणामेषां वसूनां माभेर्मारोमो येषां किञ्चनाम मधु याते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागं रुद्राय कवचे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नः शमशत्विपदश्चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोदनो मयस्वति क्षयद्वीराय नमसा विधेमते
यच्छञ्जयोश्च मनुराजते पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमतमानोऽर्भकं मानवुक्षं मानोऽवनिष्ठिधनं मोदमातरं प्रियामानस्तनुवा रुद्ररीरिषः मानस्तोकेतनये मानआयुषि मानो गोषुमानो अस्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधे अविष्मन्तो नमता विधेमते आरात्ते गोघ्नवतपूरुषज्ञे क्षयद्वीराय नमस्मेते हस्तु रक्षाजनोऽधिजदेव ब्रूह्यधाजन शर्म यच्छद्विबर्हाः स्तुशिष्युदङ्गर्तसदं युवानमृगन्न भीम मुपहत्मुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निबन्धु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामखबद्धस्तनुष्वमीढस्तोकाय तनजाय मृडया लीढुष्टमशिवतम शिवो नः सुमना भव परमे वृक्षायुधन्विदाय कृत्यं वधान आचर पिनाकं बिभ्रदागहि विगिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम्भेतजोऽन्यमस्मन्निव बन्धुराः सहस्राणि सहस्रधा बाहुभोस्तव हेतयः तासामीशानो भगवः पराधीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्रादिभूम्याम् एषागुं सहस्रयोजने वधन्वानि धन्मभि अस्मिन्महत्यर्नवेऽन्तरिक्षे भवाधि नीलग्रीवाशिधिकण्ठाः शर्भा अधः क्षमाचराः नीलग्रीवाशिधिकण्ठादिवगं रुद्रावुपश्रिताः ये वृक्षेषु धक्तिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिगागस्तपर्जिनः ये अन्येषु विविध्यन्ति पात्रेषु विपदो जनानु ये पधाम्बधिरक्षय ऐलवृदाचव्युधः ये तीर्थानि प्रचरन्ति सुगावन्तो निषङ्गिणः तयेतावन्तश्च भूजागूंश्च दिशो रुद्राभिदक्षिरे येषागूंसहस्रयोजने वधन्वानि तन्महि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वादो वर्षमशवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेजं विस्मो यश्च नोद्वे स्थितम्भो जम्भे दधामि त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृताधु योरुद्रोऽग्नौ योऽक्षयवोषधीषु योरुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टिः यक्षिषस्तु सन्दाजो विश्वस्य क्षयति भेषजस्य यक्षामहे सोमनसाय रुद्रं नमो भिर्देवमसुरं नुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः एते सहस्रमयुधं वाजा मृत्योर्मर्त्याय हन्तवे तान्यज्ञस्य मायजा दर्भानवयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसुरुद्रो मा विशान्तकः तेनान्येनाप्याजस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्तिः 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 अग्नाविष्णुर्दोषधेमावर्धन्तु वाङ्गिरः गुम्नैर्वाजेभिरागतं वाजश्च मे प्रथमश्च मे प्रयतिश्च मे प्रतिष्ठश्च मे भीतिश्च मे कटुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे दहश्च म आयुश्च मे जराच म आत्मा च मे तनूश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे पुरोगुंधि च मे शरीराणि च मे ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे म्भश्च मे धेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुजा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुहृदं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च म अर्धं च म अर्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धुतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च म अर्तं च मे मृदं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे सूषा च मे सुदिनं च मे
ऊर्च मे सुनृदा च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीधिश्च मे दुहिश्च मे वृष्टिश्च मे जैत्रं च औद्भिद्यं च मे रयिश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभुजा मे प्रभुच मे बहुच मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूजवाश्च मे अन्नं च मे क्षुच्च मे व्रीहयश्च मे जवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नभश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च मे आपश्च मे विरुधश्च मवौषधयश्च मे कृष्णपच्चं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे रथश्च मे हेमश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे नष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे अश्विनौ च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे धियश्च मे इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाम्भ्यश्च मेऽधिपतिश्च मे उपागुंसुश्च मे अन्तर्यामश्च मे ऐन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्धीज मे आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऋतुग्रहाश्च मेधिग्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पाप्नीवतश्च मे हारियोजनश्च मे वामिध्वश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे सुयश्च मे जमधाश्च मे ग्रावाणश्च मे स्वरवश्च मे उपरवाश्च मे धिषवणेश्च मे द्रोणकलशश्च मे वाजव्यान् च मे ऊतभृक्ष मे आधवन्यश्च मे आग्नेयधञ्च मे हविर्धानं च मे गृहाश्च मे शतश्च मे पुरोडाशाश्च मे पचदाश्च मे वभृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिधिश्च मे दिदिश्च मे द्यौश्च मे शक्वरीरङ्गुलज्योतिषश्च मे यज्ञेन कल्पन्तां वृक्ष मे धाम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे अर्तुश्च मे व्रतं च मे अहोरात्रयोर्वृष्ट्या बृहद्दन्धरे च मे यज्ञेन कल्पेतां गर्भाश्च मे वत्साश्च मे त्रियविश्च मे त्रियवी च मे दत्यवाक्ष मे विद्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाक्ष मे तुर्यौही च मे पष्ठवाक्ष मे पष्ठौही च मे उक्षा च मे वशा च मरषभश्च मे वेहच्च मे मध्वाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पतां यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिष्णश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे द्वादश्च प्रथमश्च विजश्च कर्तश्च शुभश्च मूर्धा च यस्नियश्चान्त्याजनश्चान्तश्च भुवनश्च भुवनश्चाधिपतिश्च निरादेवहोर्मनुजिग्निर्बृहस्पतिरक्षामधारिहंसे देवातु उक्तवाजः पृथिवी मातर्मामायुंशेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्याः मनुष्येभ्यस्तं देवा अवन्तु शोभाजी पितरो न वदन्तु ओम शांति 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 ओम दक्षिणयोरावणीमहे गातुं विघ्नाय गातुं विघ्नपतये देवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नास्तु ध्रुवदे संजदुष्पदे ओम शांति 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 सातुदीर्षा पुरुषः सहस्राक्षो सहस्रभाः सभामिं विश्वदा वृत्वा तदिष्ठद्दशाङ्गुलं
पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं उदामृतत्वस्येषानः यदन्नेनातिरोहति एतावान् समहिमा तौज्जाजागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्भवदैत्पुरुषः पादोऽस्नेहा भवात् पुनः ततो विश्वं जक्रामतु शासनानशने अभि तस्मात् विराडजाजद विराजो अधिपूरुषः स जातोऽत्यरिच्यत पश्चाद्भूमिमथापरः यत्पुरुषेण हविषा देवायज्ञमतन्मदा तस्मतोऽस्यासीदाज्यं ग्रीष्मयुग्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तशमिधः कृताः देवायजज्ञन्तन्वानाः अपध्नन् पुरुषं वशुं तं यज्ञं परिधि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवायजन्ता साध्यार्षयश्चये स्मादिघ्ना सर्वभूतः तजस्सामानजिग्निरे चन्दागुं जिग्निरे तस्मादु यजुस्तस्मादजाजदा तस्मादश्वाजाजन्त एके च भयाततः गावोह जिग्निरे तस्मादु तस्माज्जाता अजावयः यत्पुरुषं यदधुः कलिधाव्य कल्पयन् भङ्गिमस्य गो बाहु काभूरुपादावुच्येते ब्राह्मणो अस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैष्ण्यः तद्भ्यागुं शूद्रो अजाजद चन्द्रमा मनसो जातः चक्षुः सूर्यो जाजद मुखादिन्द्रश्चाग्निश्च प्राणाद्वाजुरजाजद नाभ्या आसीदन्तरिक्षं शेष्णोद्यो समवर्तत तद्भ्यां भूमिर्दिशः श्रोत्रादु तथा लोकागुम् अकल्पयन् वेदाहमेतं वृषंहान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता परस्नातिमुदाजहार चक्रः प्रभिद्वान् वृषसूत्रः तमेवं विद्वानमृते भवति नान्यः पन्था जनाज विद्यते यज्ञेन यज्ञमयन्त देवाः तानि धर्माणि प्रथमानि यासन् ते हनाकं महिमान सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्भूतः पृथिव्येरथाश्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदद्रूपमेधि तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं ब्रह्मान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत यभवति नान्यः पन्था विदिते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्मै धीराः परिजानन्ति योनिं मरीचीनां मतमिच्छन्ति वेदतः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मणे तजं ब्राह्मं जनयन्तः देवा अग्रे ततब्रुवन् तस्वैवं ब्राह्मणो विद्यात् तस्य देवा संवशे ह्रीच्यते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनीषाण अमं मनीषाण सर्वं मनीषाण तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् चिन्नास्तु द्विपदे चतुष्पदे ओम शांति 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 श्री भगवान शंकर स्वामिने नमः वामदेवाय नमः शुद्धोदक स्नानं समर्पयामि विचक्रमे त्रयधानुदेवं समोढमस्य भागं करे विष्णुर्विष्णुर्विष्णुर्विष्णुर्विष्णुः तदंगा कलशाराधनं करिष्ये कलशे गन्धपुष्पाक्षतैरभ्यर्च्य कलशे गन्ध पुष्पाक्षतैरभ्यर्च्य कलशोपरि हस्तन्निधाय ओम कलशस्य मुखे विष्णुः कंठे रुद्रसमाश्रितः मूले तत्र स्थितो ब्रह्म मध्ये मातृगुणा स्मृतः कुक्षोदसागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽधयजुर्वेद सामवेद च धर्मणः अङ्गे तु दहिता सर्वे कलशाम्बुसमाश्रिताः ओम आकलशेषु धावते पवित्रे परिशिच्यते क्षैर्यज्ञेषु वर्धते आपो वायुर्ब्रह्म विश्वा भूतान्याव प्राणावापः अशवापो नमापो मृतमाप स्मराणापो विराडाप स्मराणाप छन्दागुष्यापो ज्योतिगुष्यापो युजागुष्याप सत्यवाप सर्वा देवता आपो भूर्भुवस्वरापवं गंगे च मुने च गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् नरसिंहकुरु कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी विख्याता पञ्चगङ्गापगीतिताः आयान्तु देवपूजार्नुक्षेकारकाः सर्वतीर्थानावाक्या कलशोदकेन शंखं प्रक्षाल्य ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः श्रीरङ्गैः दुष्टुवागुंसस्तनोभिः यजेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षोरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शान्ति शान्ति शान्तिः कलशोदकेन शंखं प्रक्षाल्य क्षालितशंखमाधारे निक्षिप्य शंखे जलमापूर्य गन्धपुष्पाक्षतैरभ्यर्च्य शंखमूले ब्रह्माणमावाहयामि
शङ्खमध्ये महाविष्णुमावाहयामि शङ्खहृदये आदित्यमावाहयामि शङ्खाग्रे गंगा सरस्वतीमावाहयामि शङ्खादौ चन्द्रदेवत्वं कुक्षोवर्णदेवतं पृष्ठे प्रजापतिस्तत्रग्रे गंगा सरस्वती कंबुरासागरोत्पन्ना विष्णाविषकरे पूजित सर्वदेवेभ्यः पाञ्चजन्य नमोस्तुते पाञ्चजन्यादि विद्महे पापमानाय धीमहि तन्न शङ्खः प्रचोदयात् शङ्खोदकेन अभिषेकमण्डपादि अभिषेकोपकरणानि देवमात्मानं सम्प्रोक्ष्य कलशे किञ्चिन्निनीय पुनः शङ्खं पूरयित्वा आधारे शङ्खं संस्थाप्य शङ्खमुद्रां चक्रमुद्रां धेनुमुद्रां वदस्य ओं नमः शिवाय पीठार्चनं करिष्ये पीठमध्ये आधारशक्तिये नमः ओं कूर्माय नमः ओं महामराहाय नमः ओं नन्दाय नमः दिग्गजेभ्यो नमः प्राग्द्वारे द्वारचे नमः धात्रे नमः दक्षिणद्वारे द्वारचे नमः चण्डार्मः वचण्डार्मः पश्चिमद्वारे द्वारचे नमः जयार्मः विजयार्मः उत्तरद्वारे द्वारचे नमः दळयमः प्रभयमः मध्ये चिच्छक्ते नमः माजाशक्ते नमः क्रियाशक्ते नमः दुर्गाय नमः गमगणपते नमः क्षेत्रपालकाय नमः तन्मध्ये श्वेतद्वीपाय नमः श्वेतमध्ये कल्पवृक्षाय नमः कल्पवृक्षस्याद आसनाय नमः आसनमध्ये धाङ्गधपरिवार श्री भवानीन्द्रस्वामिने नमः ध्यानं शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयोदवहंसाङ्कुशं वामभागे नानालङ्कारयुक्तस्फटिकमणिनिभं पार्वतीशं नमामि वागर्धाविव सम्पृक्तौ वागर्धप्रतिपत्तये जगदप्पितरौ वन्दे पार्वती परमेश्वरौ श्रीभवानीन्द्रस्वामिने नमः ध्यायामि ध्यानं समर्पयामि सद्यो जातं प्रपद्यामित्यावाहयामि सद्यो जाताय वै नमो नमः आसनं समर्पयामि भवे भवेन पादयोः पाद्यं समर्पयामि अतिभवे भवत्वा मस्तयोः अर्घ्यं समर्पयामि भवोद्भवाय नमः तमनीं समर्पयामि वामदेवाय नमः स्नानम् ओम अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप् छन्दः अघोर ऋषिः सङ्कर्षणमूर्तिस्वरूपो ज्योतावादित्यः परमपुरुषस्य एष रुद्रो देवता अग्निकृजनमाजामिष्टगाजागुम् एकरुद्रीये जपाभिषेचने विनियोगः सकलस्य श्रीरुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः रुद्रानुष्टुभः तिस्रः पङ्क्तयः सप्तानुष्टुभाद्वे जगत्यौ परमेश्वर ऋषिः साम्ब सदाशिवनुग्रह प्रसाद सिद्ध्यर्थे भक्तिज्ञानपूर्वक धर्मकार्याचरण योग्यता सिद्ध्यर्थे समस्तभावक्षयार्थे सर्वप्रायश्चित्तार्थे व्याधिमोचनार्थे जीवितार्थे मोक्षार्थे भवानीन्द्रस्वानुग्रह प्रसादार्थे जपाभिषेचने विनियोगः ओं नमः शम्भवे च अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः ओं मया भवे च दर्शपूर्णमासात्मने दजनीभ्यां नमः ओं नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्यां नमः ओं मयस्कराय च निरूढभशबन्धात्मने अनामिकाभ्यां नमः ओं नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः ओं शिवतराय च सर्वकर्तात्मने कृतलकरपृष्ठाभ्यां नमः ओं नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः ओं मया भवे च दर्शपूर्णमासात्मने सरसे स्वाहा ओं नमः शङ्कराय च चातुर्मास्यात्मने शिखायै वषटौ ओं मयस्कराय च निरूढभशबन्धात्मने कवचाय हुम् ओं नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषडौ ओं शिवतराय च सर्वकर्तात्मने अस्राय वटौ भूर्भुवस्फुरामिग्बन्धः ध्यानम् आपातालनभस्थलान्त भुवन ब्रह्माण्डमाविस्फुरतु ज्योतिस्फाटिकलिङ्गमूलिबलधत् पूर्णेन्दुभान्तां भवैः अस्तोकाप्रतलोकमीशमनिशं रुद्रानुवाकाञ्जपन् ध्यायेन्नीप्सितसिद्धये धृतिपदं विप्राभिषिञ्चेच्छिवं ब्रह्माण्डव्याप्तदेह भसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः कलितशशिगलाश्चण्डकोदण्डहस्ताः यक्षा रुद्राक्षभूषाः प्रणतभयहरः शाम्भवामूर्तिभेदाः रुद्रा श्रीरुद्रसूक्त प्रकटितविभवानः प्रयच्छन्तु सौख्यम् ओं शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मे अर्धञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामजश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ओं नमो भगवते रुद्राय ओं नमस्ते रुद्रमन्यवबुधोद इषभे नमः नमस्ते अस्तु सन्वने बाहुभ्यामदते नमः यात इषुस्यवतमः शिवं बभूवते धनुः शिवाचरव्याजातवतया नो रुद्रमणय याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासिन्दमया गृहन्दाभिजागशीः
यामिषं गिरिशन्तहस्ते बिभर्षस्तवे शिवां गिरित्रदां गुरुमाहितं ये पुरुषं जगदु शिवेन वजधात्वा गिरिसाच्छा वदामसि यथा न सर्वमिज्जगदयक्ष्मगुं सुमना असतु अभ्यवोचदधिवक्ता प्रथमो देव्याभिषगु अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणपदमभ्रः सुमङ्गलः ये चेमागं रुद्राभितो दिक्षुषिधातः त्रशो वैशाखं हेडजीमहे ओं नमः शिवाय असव्यावसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नदहार्यः उतैनं विश्वाभूतानि च दृष्टो मठयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुजे अथो जय सत्पानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्मनः स्मोभयोरार्तिहोर्ध्यां याश्च देहस्तैषभः पराता भगवो भव अपतत्यधनुस्वगं सहस्राक्षसदे शुधे निहिरेल्यानां मुखाशिवो न सुमना भव विजह्नः कपर्दिनो विशल्यो बाणभागं मुदा अनेशन्नस्येषभाभुरस्त्रिशङ्गतिः यातेः धर्मेढष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्वमेक्ष्मया परिभुजा नमस्ते अस्माजुधाजानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान्वृणक्तविश्वतः अधो य इषुधिस्तवारे अस्मन्निषेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्येदिशाञ्जपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराजद्विषीमते पदीनां पतये नमो नमः बभ्रुषाय निव्याधिनेन्नानां पतये नमो नमः हरिकेशायोपवीदिने पुष्टानां पतये नमो नमः भवस्य हेत्यै जगतां पतये नमो नमः रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूतायाहन्त्या यवनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमः मन्त्रणे वाणिजाय कक्षाणां पतये नमो नमः भुवन्तये वारिवस्कृतायूषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वानां पतये नमः नमः सहमानाय व्याधिना व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थाजूनां पतये नमो नमो निचेरवे परिजराजारण्यानां पतये नमो नमः स्रुकाभिभ्यो जिघागुंभ्यो उष्णतां पतये नमो नमः सिमभ्यो नक्तं जरद्भ्यः प्रकृन्तानां पतये नमो नमः पुष्टीषिणे गिरिजराजकुलुञ्चानां पतये नमः इषुमद्भ्यो धन्वाभिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आजच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमो सिद्भ्यो विद्यद्भ्यश्च वो नमो नमः आशीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रुगुंहतीभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः यशगुरुभ्यो धन्वगुरुभ्यश्च वो नमो नमः मृगयुभ्यः कानिभ्यश्च वो नमो नमस्ताभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विभिष्टाय च नमो मेढष्टमाय शेषुमते च नमो हरस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवेजाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्मिजाय च वस्वन्याय च नमः श्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वभाजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्धियाय च नमः शोभ्याय च प्रतिधर्याय च नमो
यां याज च क्षेम्याज च नमो वरवर्याज च कल्याज च नमः श्लोक्याज च अवसान्याज च नमः वन्याज च कक्ष्याज च नमः श्रभाज च प्रतिश्रभाज च नमः आशुषेणाज च सुरधाज च नमः शूराज च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचने च नमः श्रुताज च श्रुतसेनाज च नमो दुन्दुभ्याज च हनन्याज च नमो धृष्णवे च प्रमृषाज च नमो दूताज च प्रहिताज च नमो निषङ्गिणे शेषुधमते च नमस्तीक्ष्णे च भेदाज धने च नमः स्वाजुधाज च सुधन्वने च नमः श्रुत्याज च पथ्याज च नमः काट्याज च नीत्याज च नमः सूद्याज च धरस्याज च नमो नाभ्याज च वैषन्ताज च नमः कूप्याज च पट्याज च नमो वर्ष्याज च नमो मेघ्याज च विद्युत्याज च नमः जीध्रिजाज च तप्याज च नमो वात्याज च रेष्म्याज च नमो वास्तव्याज च वास्तुभाज च हर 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 नमः सोमाज च रुद्राज च नमस्ताम्राज च ऋणाज च नमः शङ्गाज च पशुपतये च नमः उग्राज च भीमाज च नमो अग्रे वधाज च दूरे वधाज च नमो हन्त्रे च हनीयधे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराज नमः शम्भवे च मयो भवे च नमः शङ्कराज च मयस्कराज च नमः शिवाज च शिवतराज च नमस्तीर्ध्याज च कूल्याज च नमः भार्याज च भार्याज च नमः प्रतरणाज चोत्तरणाज च नमः आतार्याज च लाद्याज च नमः षष्प्याज च भेन्याज च नमः सिगत्याज च प्रभाक्याज च नमः हिरण्याज च प्रबध्याज च नमः चिगुंसिलाज च क्षयणाज च नमः कपर्दिने च पुलस्तजे च नमो गोष्ठ्याज च गृह्याज च नमः स्तल्फ्याज च येह्याज च नमः काट्याज च वरेष्ठाज च नमो हृदयाज च निवेश्याज च नमः पागुंसव्याज च रजस्याज च नमः शुष्क्याज च हरित्याज च नमो लोप्याज चोलप्याज च नमः भूर्मिजाज च सोर्म्याज च नमः पर्ण्याज च वर्णशत्याज च नमो पघुरमाणाज च विघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो वक्षिरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पदे दरिद्रं नीरलोहित येषां पुरुषाणामेषां वसूनां माभेर्मारोमो येषां किञ्चनामधु याते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागं रुद्राय तमसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नः शमशत्यपदश्चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोदनो मयस्वति क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुराजते पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमतमानोऽर्भकं मानभुक्षन्तमुतमानभुक्षितं विचित्रमे त्रयधानुदेवतां समूढमस्य भागं करे विष्णुर्विष्णुर्विष्णुर्विष्णुः तदङ्गा कलशाराधनं करिष्ये कलशे गन्धपुष्पाक्षतैरभ्यर्च्य कलशे गन्ध पुष्पाक्षतैरभ्यर्च्य कलशस्योपरि हस्तन्निधाय ओम कलशस्य मुखे विष्णुः कंठे रुद्रसमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगुणा स्मृताः कुक्षोदसागरातर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽधयजुर्वेद सामवेदाक्षधर्मणः अङ्गे तु दहिता सर्वे कलशाम्बुसमाश्रिताः ओम आकलशे सुधावति पवित्रे परिशिष्यते क्षैर्यज्ञेषु वर्धते आपो वायुन्द्रवं विश्वा भूतान्याव प्राणावापः अशवापो नमापो मृतमाप स्मराणापो विराणाप स्मराणाप छन्दागुष्यापो ज्योतिगुष्यापो युजागुष्याप सत्यवाप सर्वा देवता आपो भूर्भुवस्वरापवं गंगे चमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेस्मिन् सिन्धुरु कावेरी तुङ्गभद्रा कृष्णवेणी च गौतमी भागीरथी विख्याता पञ्चगङ्गापकीर्तिताः आयान्तु देव पूजार्क्षेकारकः सर्वतीर्थानावाक्य कलशोदकेन शङ्खं प्रक्षाल्य ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः श्रीरङ्गैः दुष्टुवागुंसस्तनोभिः यजेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षोरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शान्ति शान्ति शान्तिः कलशोदकेन शङ्खं प्रक्षाल्य क्षालितशङ्खमाधारे निक्षिप्य शंखे जलमापूर्य गन्धपुष्पाक्षतैरभ्यर्च्य
शंखमूले ब्रह्माणमावाहयामि शंखमध्ये महाविष्णुमावाहयामि शंखहृदये आदित्यमावाहयामि शंखाग्रे गंगा सरस्वतीमावाहयामि शंखादौ चंद्रदेवत्वं गुक्षोवर्णदेवतं वृक्षे प्रजापतिस्तत्रग्रे गंगा सरस्वती पंपुरासागरोत्पन्ना विष्णाविकरे पूजित सर्वदेवेभ्यः पांचजन्य नमोस्तुते पांचजन्यादि विद्महे पापमानाय धीमहि तन्न शंखः प्रचोदयात् शंखोदकेन अभिषेकमण्डपादि अभिषेकोपकरणानि देवमात्मानं सम्प्रोक्ष्य कलशे किञ्चिन्निनीय पुनः शंखं पूरयित्वा आधारे शंखं संस्थाप्य शंखमुद्रां चक्रमुद्रां धेनुमुद्रां प्रदर्श्य ओम नमः शिवाय पीठार्चनं करिष्ये पीठमध्ये आधारशक्तिये नमः ओम कूर्माय नमः ओम महामराहाय नमः ओम नन्दाय नमः दिग्गजेभ्यो नमः प्राग्द्वारे द्वारचे नमः धात्रे नमः दक्षिणद्वारे द्वारचे नमः चण्डार्मः वचण्डार्मः पश्चिमद्वारे द्वारचे नमः जयार्मः विजयार्मः उत्तरद्वारे द्वारचे नमः दळयर्मः प्रभयर्मः मध्ये चिच्छक्ते नमः माजाशक्ते नमः क्रियाशक्ते नमः दुर्गार्मः गमगणपते नमः क्षेत्रपालकाय नमः तन्मध्ये श्वेतद्वीपाय नमः श्वेतमध्ये कल्पवृक्षाय नमः कल्पवृक्षस्याद आसनाय नमः आसनमध्ये धाङ्गधपरिवार श्री भवानीन्द्रस्वामिने नमः ध्यानं शान्तं पद्मासनस्थं शशिधरमकुटं पंचवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयोदवहंसाङ्कुशं वामभागे नानालङ्कारयुक्तस्फटिकमणिनिभं पार्वतीशं नमामि वागर्धाविव सम्पृक्तौ वागर्धप्रतिपत्तये जगदप्पितरौ वन्दे पार्वती परमेश्वरौ श्रीभवानीन्द्रस्वामिने नमः ध्यायामि ध्यानं समर्पयामि सद्यो जातं प्रपद्यामित्यावाहयामि सद्यो जाताय वै नमो नमः आसनं समर्पयामि भवे भवेन पादयोः पाद्यं समर्पयामि अतिभवे भवत्वामस्तयोः अर्घ्यं समर्पयामि भवोद्भवाय नमः तमनीं समर्पयामि वामदेवाय नमः स्नानम् ओम अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप् छन्दः अघोर ऋषिः सङ्कर्षणमूर्तिस्वरूपो ज्योतावादित्यः परमपुरुषस्य एष रुद्रो देवता अग्निकुरुजनमाजामिष्टगाजागुम् एकरुद्रीये जपाभिषेचने विनियोगः सकलस्य श्रीरुद्राध्यायस्य श्रीरुद्रो देवता एकागायत्री छन्दः रुद्रानुष्टुभः तिस्रः पङ्क्तयः सप्तानुष्टुभाद्वे जगत्यौ परमेश्वर ऋषिः साम्ब सदाशिवनुग्रह प्रसाद सिद्ध्यर्थे भक्तिज्ञानपूर्वक धर्मकार्याचरण योग्यता सिद्ध्यर्थे समस्तभावक्षयार्थे सर्वप्रायश्चित्तार्थे व्याधिमोचनार्थे जीवितार्थे मोक्षार्थे भवानीन्द्रस्वानुग्रह प्रसादार्थे जपाभिषेचने विनियोगः ओम नमः शम्भवे च अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः ओम मया भवे च दर्शपूर्णमासात्मने तजनीभ्यां नमः ओम नमः शंकराय च चातुर्मास्यात्मने मध्यमाभ्यां नमः ओम मयस्कराय च निरूढ़वशबंधात्मने अनामिकाभ्यां नमः ओम नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः ओम शिवतराय च सर्वकर्तात्मने कृतलकरपृष्ठाभ्यां नमः ओम नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः ओम मया भवे च दर्शपूर्णमासात्मने सरसे स्वाहा ओम नमः शंकराय च चातुर्मास्यात्मने शिखायै वषटौ ओम मयस्कराय च निरूढ़वशबंधात्मने कवचाय हुम् ओम नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषडौ ओम शिवतराय च सर्वकर्तात्मने अस्त्राय वटु भूर्भोत्पुरामिग्बन्धः ध्यानम् आपातालनभस्थलान्तभुवन ब्रह्माण्डमाविस्फुरतु ज्योतिस्फाटिकलिङ्गमौलिवलसत् पूर्णेन्दुभान्तां भवैः स्तोकामृतलोकमीशमनिशं रुद्रानुवाकाञ्चमं ध्यायेन्नेप्सुतिशद्धये धृतिपथं विप्राभिषिञ्चेच्छिवं ब्रह्माण्डव्याप्तदेहा हसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाक्तवर्गाः ललितशशिकलाश्चण्डकोलहस्ताः दक्षारुद्राक्षभूषाः गणदभयहरः शाम्भवामूर्तिभेदाः रुद्राश्रीरुद्रसूक्तः प्रकाटिन्दभवानयच्छन्दुसौख्यम् ओम शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे प्रवीणञ्च मे गन्धाच मे धत्ताच मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे भक्तिश्च मे नाश्च मे भूश्च मे वसूश्च मे क्षीरञ्च मे नमश्च मे मृदञ्च मे यक्षञ्च मे नामश्च मे जीवाश्च मे दीर्घायुश्च मे ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रभ्यो नमः नमस्ते
प्रदानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आदित्यभ्यो विसृजद्भ्यश्च वो नमो नमः सिद्धो विद्यद्भ्यश्च वो नमो नमः आशीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रुबुम्भतीभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः शुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः